श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री द्वादश नाम पंचर स्तोत्रम्। पुरस्तात् केशव पातु चक्रे जाम्बूनद प्रभः पश्चान्नारायण शङ्की नीलजीमूत सन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेयाम् अरविन्दाभो मुसली मधुसूदनः त्रिविक्रमकट्कपाणिर् निवृत्त्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभ श्रीधर पट्टसायुधः विद्युत्प्रभो ऋषिकेशो यवाच्यां दिशि मुद्गरीं हृत्पद्मे पद्मनाभो मे सहस्रार्क समप्रभः सर्वायुधः सर्वशक्तः सर्वज्ञः सर्वतोमुखः इन्द्रगोपः संगाश पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरस्थितः एवं सर्वत्र मच्छिद्रं नाम द्वादश पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन ॐ नम इति श्री द्वादश नाम पंजर स्तोत्रम् समाप्तम्।